ॐ नमो भगवते वासुदेवाय। द्वितीयस्कन्धः अथ द्वितीयोऽध्यायः। श्रीशुक उवाच एवं पुरा धारणयात्मयोनिर्नष्टां स्मृतिं प्रत्यवरुध्य तुष्टात् तथा ससर्जेदममोघदृष्टिः रध्यापयात् प्राग्ववसाय बुद्धिः। शाब्दस्य हि ब्रह्मण एष पन्था यन्नामभिर्ध्यायति धीरपार्थैः परिभ्रमंस्तत्र न विदन्तदेऽर्थान् मायामये वासनया शयानकाम् अद कविर्नामसु यावदर्थः स्यादप्रमत्तो व्यवसाय बुद्धिः सिद्धेऽन्यर्थे न यतेत तत्र परिश्रमं तत्र समीक्षमाणः सत्यांशितौ किं कशिपो प्रयासैः बाकौ स्वसिद्धे ह्यपबर्हणै किं सत्यञ्जलौ किं पुरुधानपात्र्या दिग्वल्द्वालदोसति किं दुकूलैः चीराणि किं पदिन सन्धि दिशन्ति भिक्षां नैवां कृपा परभृदः सरितोऽप्यशुष्यन् रुद्धा गुह्का किमजिदो बदिनोपसन्नान् कस्मात् भजन्ति कवयोदनधुर्मदान्तान् एवं स्वचित्ते स्वद एव सिद्ध आत्मा प्रियोऽर्थो भगवानन्दः तं निर्वृत्तो यन्नियतार्थो भजेत संसारकेतु परमश्च यत्र कस्तां त्वनादृत्य परानुचिन्दाम् अमृते पशून सतीं नाम युञ्ज्यात् पश्यन् जनं पतितं वैतरण्यं स्वकर्माजान् परितापाञ्जुषाणाम् केचित् स्वदेहन्दार्हृदयावकाशे प्रादेशमात्रं पुरुषं वसन्दं चतुर्भुजं कञ्जरधाङ्गशङ्ख गदाधरं धारणया स्मरन्ति प्रसन्नवक्त्रं नलिनायते क्षणं कदम्ब किञ्चिर्कप्पिशङ्गवाससं लसन्महारत्नहिरण्मयाङ्गदं स्फुरन्महारत्नकिरीटकुण्टलम् उन्निद्रहृत्पङ्कजकर्णिकालये योगेश्वरास्थापितपादपल्लवं श्रीलक्ष्मणं कौस्तुभरत्नकन्दर अम्लानलक्ष्म्या वनमालयाचितं विभूषितं मेखलयाङ्गुलीयकैः महादनैरूपरूपकिङ्गणादिभिः स्निग्धामलाकुञ्चितनीलकुन्दलैः विरोचमाना नखकासपेशलम् आदीनलीलाहसिते क्षणोलसद् भ्रूभङ्गसंसूचितभ्रूर्यनुग्रहम् ईक्षेदचिन्तामयमेनमीश्वरम् यावन्मनोधारण यावतिष्ठदे एकैकशोऽङ्गानि धियानुभावयेत् पादादि यावद्धसिदं गदाभृतः जिदं जिदं स्थानमपोह्य धारयेत् परं परं शुद्ध्यन्ति धीर्यथा यथा यावन्न जायेद परावरेऽस्मिन् विश्वेश्वरे द्रष्टदि भक्तियोगः तावत्स्थवीय पुरुषस्य रूपं क्रियावसाने प्रयतस्मरत स्थिरं सुखं चासनमाश्रितो यदा जिहासुरिमग्मग्नलोकं काले च देशे च मनो न सञ्जयेत् प्राणानि यश्चेन्मनसा जितासुः मनस्वबुद्ध्या मलया नियम्य क्षेत्रज्ञ एतां निनयेत्तमान्मनि आत्मानमात्मन्यवरुध्य धीरो लब्धोपशान्तिर्विरमेत कृत्यात् न यत्र कालो निमिषां परप्रभुः कुतो न देवा जगदां य ईश्वरे न यत्र तत्त्वं न रजस्तमश्च न वै विकारो न महान् प्रधानम् परं पदं वैष्णवमान्मदन्ति तत् यन्नेदि नेदित्यदतुत्सितृक्षवः विसृज्य दौरात्म्यमनन्यसौहृदा हृद्योपगुह्यार्ह पदं पदे पदे इत्थं मुनिस्तु परमेद्वस्थितो विज्ञानदृग्वीर्यसुरन्दिराशयः स्वपार्षिन्नापीड्य गुदं यतो ततो निलं स्थानेष्युष्टः सूनमये जितक्लमः नाभ्यां स्थितं हृद्यधिरोप्य तस्माद् उदानगदोरसितं नयेन्मुनिः तदोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत तस्माद् भ्रुवोरदन्तरमुन्नयेत
निरुद्ध सप्तायदनोपनपेक्षः स्थित्वा मुहूर्तार्थमकुण्ठदृष्टिर्निर्भिद्य मूर्धन् विसृजेत् परं गतः यदि प्रयास्यन् नृपपारमेष्ठ्यं वैहायसानामुदद्विहारम् अष्टाधिपत्यं गुणसन्निवाये सहैव गच्छेन्मनसेन्द्रियैश्च योगेश्वराणां गतिमाहुरन्दर् बहिस्त्रिलोक्या पवनान्तरात्मनां न कर्मभिस्तां गतिमाप्नुवन्ति विद्यादपो योगसमाधिभाजां वैश्वानरं यादि विहाय सागत सुषुण्मया ब्रह्मपथेन शोचिषां विधूतकल्पोदहरेरुदस्तात् प्रयाति चक्रं नृपशैशुमारं तद्विश्वनाभिं त्वदिवर्त्य विष्णो अरणीया विरजेनात्मनैकः नमस्कृतं ब्रह्मविदामुपैति कल्पायुषो यद्विबुधारमन्दे अदो अनन्तस्य मुखानलेन दन्दह्यमानं स निरीक्ष्य विश्वं निर्यादिसिद्धेश्वरजुष्टधिष्ण्यं यद्वैपराध्यं तदुपारमेष्ठ्यं न यत्र शोको न जरात् न मृत्युर्नार्तिर्न चोदेवहृदे कुतश्चित् यच्चित्तदोदकृपयानि वदं विदां दुरन्तदुःखप्रभवानुदर्शनात् तदो विशेषं प्रतिपद्य निर्भय तेनात्मनापो न ललं मूर्तिरत्वनन् ज्योतिर्मयो वायुमुपेत्य काले वायुआत्मनाखं बृहदात्मलिङ्गं घ्राणेन गन्धं रसनेन वैरसं रूपं तु दृष्ट्या श्वसनं त्वचैव श्रोत्रेण चोपेत्य नभो गुणत्वं प्राणेन चाकूतिमुपैति योगी सभूतसूक्ष्मेन्द्रियसन्निकर्षं मनोमयं देवमयं विकार्यं संसाद्य गत्या सहतेन याति विज्ञानतत्त्वं गुणसन्निरोधं तेनात्मनात्मानमुपैति शान्तम् आनन्दमानन्दमयोऽवसाने एतां गतिं भागवतीं गतोय स वै पुनर्नेव विशचेर्जतेऽङ्गः एते श्रुतिस्ते नृपवेदगीते त्वयाभिपृष्टेन सनातने च ये वै पुरा ब्रह्मण आहपृष्ट आराधितो भगवान् वासुदेवः न ह्यतोऽन्यः शिवः पन्थां विशदः संसृता विह वासुदेव भगवति भक्तियोगो यतो भवेत् भगवान् ब्रह्म कार्तन्येन त्रिरनिश्य मनीषया तदध्यवस्यत् कूटस्थो रतिरात्मन् यदो भवेत् भगवान् सर्वभूतेषु लक्षितः स्वात्मना हरिः दृश्यैर्बुद्ध्यादिभिर्भृष्टा लक्षणैरनुपामापकैः तस्मात् सर्वात्मना राजन् हरि सर्वत्र सर्वदा श्रोतव्यकीर्तितव्यज्ज स्मर्तव्यो भगवान् नृणां पिबन्ति ये भगवद आत्मनः सदां कथामृतं श्रवणपुटेषु संभृतं पुनन्ति ते विषयविदूषिताशयं व्रजन्ति तच्चरणः सरोरुहान्तिकम् इति श्रीमद्भागवते महापुराणे पारमहस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानवर्णनं नाम द्वितीयोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा। नारायण अखिल गुरो भगवन् नमस्ते।